श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणनां त्वा गणपतिगुं हवामहे कविं कवीनां मुभमश्रवस्तवं ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीपति दीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। ॐ भ्रातरग्निं भ्रातरिन्द्रगुं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विना भ्रातर्जितं भूषणं ब्रह्मणस्पतिं भ्रातर्जितभगमुग्रगुं हुवेम भ्रातः सोममुतरुद्रगुं हुवेम वयं पुत्रमदितेर्ह्यो विदर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरच्यते राजाचिद्ध्यं भगं भक्षेभ्य भगप्रणेधर्भगः सत्यराजः भगेमान् धियमुत भदतन्नः भगप्रणो जनयगो विरश्वैः भगब्रुवर्वन्तस्यामः उदयधानीं भगवन्तस्यामः उद प्रबुद्धोदमध्येहन्ना उदोदिता भगवन् सूर्यश्च वयं देवानागं सुमतौष्यामः भग एव भगवागमस्तु देवाः तेन भयं भगवन्तस्यामः त्वं त्वावगः सर्वहिज्यो हवीमि क्षणो भगपुरयेताववेह समद्भरा योषसो नमन्था ददिघ्रावे वसुतये भताय अर्वाचीर्णं वसुमिदं वहन्नः रसमिवाश्वाभाजिनः वहन्तुरश्वावतेर्गौमतेर्न उषासः वीरमतेर्सदमुच्छन्तु भद्राः घृतं दुहानागं विश्वतप्रवीणाः यूयं पादस्वस्तिभिः सदा नः व्योमा आग्नेर्भागिरगं सन्तमता भागं शुकीर्षति अभागमग्ने तं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं वेद पुष्पवान् प्रजावाहान् पशुमान् भवति चन्द्रमा भा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वाग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति यो मश्यतपदायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमदायतनं वेद आयतनवान् भवति आपो वै चन्द्रमदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्य आयतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्य आयतनम् आयतनवान् भवति एवं वेद
योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसीयसाहिने नमो वयं दै श्रवणाय कुर्महे समे कामान् कामकामायमस्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसो हरेण नाकं निहितं गुहायां विभ्राजते सत्यदयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगात् यतयः शुद्धसत्त्वाः ते ब्रह्मलोके धुपरान्तकाले परामृतात् परिमुच्यन्ति सर्वे दहरं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसघस्थं तत्रापि दहरं गगनं विशोखस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महिषाः ओ ब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं सम्मतां देवनारायणि नमोऽस्तुते विसर्गबिन्दुमात्राणि पदवादाक्षराणि च न्यूनानि चातिरिक्तानि समस्वता ईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मयः दासो इमिति भावत्वा समस्वता ईश्वरः अन्यथा शरणं नास्ति तमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षता ईश्वरः जीवों दत्तश्री साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओम् सुंदर सुंदर विनायक सुंदर सुंदर विनायक सुंदर सुंदर विनायक सुंदर सुंदर विनायक शुभ मंगलदायक विनायक शुभ मंगलदायक विनायक कोटि सूर्य गजानन विमल गजानन अकल विघ्न हर साई गजानन अकल विघ्न हर साई गजानन ईश्वरी नंदन प्रति गजानन ईश्वरी नंदन प्रति गजानन ईश्वरी नंदन प्रति गजानन ईश्वरी नंदन प्रति गजानन सुंदर सुंदर विनायक सुंदर सुंदर विनायक शुभ मंगलदायक विनायक कोटि है विमल गजानन
विघ्नहर साई गजानन ईश्वरी नंदन कार्ति गजानन ईश्वरी नंदन कार्ति गजानन जय जय गणेश जय श्री गणेश सुंदर विनायका शिरडी महादेवा देवा शिरडी महादेवा शिरडी के साईनाथ सद्गुरुदेवा शिरडी महादेवा देवा शिरडी महादेवा प्रेम सद्गुरुदाता आदिपराशक्ति आनंद रूपिणी आदिपराशक्ति आनंद रूपिणी पत्तिनिवासिनी जगदोधारिणी आदिपराशक्ति आनंद रूपिणी जो कोई गावे जन्म जन्म के दुख बिसरावे
भक्ति निवासिनी माँ जगदोद्धारिणी माँ भक्ति निवासिनी माँ जगदोद्धारिणी माँ
शंकर ओम शिवाय ओम शिवाय। हरि बोलो हरे राम नाम, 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 हरि बोलो हरे कृष्ण नाम, हरि बोलो हरे कृष्ण नाम, हरि बोलो हरे राम नाम, हरि बोलो हरे राम नाम, हरि बोलो सत्य साई राम, हरि बोलो सत्य साई राम, हरि बोलो हरे राम नाम, हरि बोलो हरे राम नाम, हरि बोलो हरे राम नाम, हरि बोलो हरे कृष्ण नाम, हरि बोलो हरे राम नाम, हरि बोलो सत्य साई राम, हरि बोलो हरे राम नाम, हरि बोलो हरे राम नाम, हरे राम समस्तलोका सुखिनो भवन्तु, समस्तलोका सुखिनो भवन्तु। शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की।